पापकाशिनी तयानस्तनुभासन्तमया गिरिसन्ताभिजागृषीः यामिषं गिरिसन्तहस्ते विमर्शस्तवे शिवाङ्गिरित्रदाङ्कुरमाहि पुंसे पुरुषं जगदा शिवेन वचसात्मा गिरिसाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मकुं सुमना असत् अध्यमो तदधिवक्ता प्रथमो देव्योऽभिषको अहेरश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुणपदमभ्रः सुमङ्गलः ये चैवागुं रुद्रा अमितो दिक्षुश्रिता सहस्रशो वैशो गुम्भेण हीमहे अजयो भजर्पदनीलग्रीवो विलोहितः उदैनं गोपार्हशुनदशसनुहार्यः उदैनं विश्वाभूतानि सदृष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढ नमो बलाय नमो बलप्रमथनाय नमः सर्वभूततुमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो ओम नमः शिवाय सभी लोग ओम नमः शिवाय ओम नमः शिवाय ओम नमः शिवाय महायो वेदादो स्वर प्रोक्तो वेदान्तेन प्रतिष्ठितः तत्सत्त्वदेनस्य परस्य महेश्वरः हिरण्यपात्रं मधो पूर्णं दधाति मदव्योसानेति एकदा ब्रह्मण उपहरति एकदैव यजमानाय स्तेजो दधाति।